ओम श्री गुरुभ्यो नमः हरि ओम ओम पवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवाय स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरस्तुतिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः शुभमस्त्वाचं या केशवाज स्वाहा नारायणाय स्वाहा माधवाय स्वाहा हस्तमृक्षाय ओम गोविंदाय नमः अष्टभै नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः धोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः ओं श्रीं कृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः उत्तिष्ठन्तो भूतपिशाचाः एते उत्तिष्ठन्तो भूतपिशाचाः एते भौमधारकाः एतेषां विरोधेन ब्रह्म क्रमसमारभे ओं भूः प्राणानाजम्या मापोद्योतिरसोमृतं ब्रह्म भूर्भुवस्वरो मम समस्तऋतक्षेद्वारकाः परमेश्वरमुद्दिश्य श्रीपरमेश्वरः प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमन्महाविष्णुवराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्विपरार्धे श्वेतपराहकल्पे वैवस्वतं नमन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यः प्रदेशे भगवतालये भगवत्सन्निधौ कृष्णागोदावर्योर्मध्यप्रदेशे समस्तब्राह्मण हरिहरकुरुचरणसन्निधौ अस्मिन् वर्तमानेन स्वस्य श्रीपराभरामसंवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षस्य सप्तम्यां शुभततो वासरः वासरस्तु भौमासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गणविशेषनिष्ठायामस्यां शुभततौ अस्य श्रीमान् श्रीमतः गोत्रोर्भवस्य ताडपल्लगोत्रोर्भवस्य पावने नामधेयस्य वशिष्ठगोत्रोर्भवस्य प्रतिद्युदेरनामधेयस्य मंगलगोत्रोर्भवस्य प्रकाशरेड्डिनामधेयस्य भाग्यलक्ष्मीनामदेवत्याः श्रीवत्सगोत्रोर्भवस्य वेङ्कटसायिनामधेयस्य अव्यानामदेवत्याः पगडिशलगोत्रोर्भवस्य श्रीहरिप्रसादनामधेयस्य भाग्यलक्ष्मीनामधेयस्य मंगलगोत्रोर्भवस्य अप्पाजीरावनामधेयस्य श्रीलक्ष्मीनामदेवत्याः मन्दकुलगोत्रोर्भवस्य वरुणकुमारनामधेयस्य तरुणकुमारनामधेयस्य भोजनकुलगोत्रोर्भवस्य राजूनामधेयस्य इरिशट्लगोत्रोर्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटपद्मप्रियनामदेवत्याः आत्रेयसगोत्रोर्भवस्य वेङ्कटसुब्रह्मण्यतिलकल्याणनामधेयस्य राजकुलगोत्रोर्भवस्य धारवीरतनामदेवत्याः प्रभालगोत्रोर्भवस्य मुरलीचन्द्रनामधेयस्य सुमेधनामदेवत्याः श्रीकुणोलगोत्रोर्भवस्य अरुण राधा इन्दुमतिनामदेवत्याः श्रीरगुलगोत्रोर्भवस्य केशवकृष्णचैतन्यनामधेयस्य पौडबालगोत्रोर्भवस्य श्रीनिवासरावनामधेयस्य सूर्यकुमारनामदेवत्याः कमण्डलगोत्रोर्भवस्य श्रीनिवासरावनामधेयस्य जानकीनामदेवत्याः इरिशुट्लगोत्रोर्भवस्य भास्करनामधेयस्य माधवीनामदेवत्याः यज्ञेश्वरगोत्रोर्भवस्य वेङ्कटेश्वरनामधेयस्य कवितनामदेवत्याः श्रीवत्सगोत्रोर्भवस्य नागराजनामधेयस्य नीरजनामदेवत्याः कञ्चल्लगोत्रोर्भवस्य श्रीहर्षनामधेयस्य सुवर्णसगोत्रोर्भवस्य वेङ्कटेश्वरनामधेयस्य विबालगोत्रोर्भवस्य वेङ्कटेश्वरनामधेयस्य पवनकुमारनामधेयस्य विद्यानामदेवत्याः नागरगोत्रोर्भवस्य वैगराजरेड्डिनामधेयस्य वरलक्ष्मीनामदेवत्याः नवश्यगोत्रोर्भवस्य जगदीश्वरनामधेयस्य जगदीश्वरावनामधेयस्य नन्दिगोत्रोर्भवस्य अशोककुमाररेड्डिनामधेयस्य श्रीरतनामदेवत्याः गोपालगोत्रोर्भवस्य वासुकीनामधेयस्य प्रबल्लगोत्रोर्भवस्य ऋषिगोत्रोर्भवस्य रेश्मानामदेवत्याः नमलगोत्रोर्भवस्य वेङ्कटडिल्लीश्वरीनामदेवत्याः पशुमनेलगोत्रोर्भवस्य वेङ्कटनरसिंहरावनामधेयस्य उडुबलगोत्रोर्भवस्य अनिरुद्धरेड्डिनामधेयस्य उळ्वालगोत्रोर्भवस्य चन्द्रलेखनामधेयस्य कृष्णारगोत्रोर्भवस्य श्रीनिवासनामधेयस्य श्रीकमण्डलमहर्षिगोत्रोर्भवस्य श्रीनिवासनामधेयस्य यनुगण्टिगोत्रोर्भवस्य प्रभुन्नतगोत्रोर्भवस्य वेङ्कटरमेशबाबुनामधेयस्य गौतमीनामदेवत्याः गुणोलगोत्रोर्भवस्य शशिकान्तनामधेयस्य कौण्यगोत्रोर्भवस्य नारायणस्वामिनामधेयस्य नागश्रवन्तीनामदेवत्याः आमदालगोत्रोर्भवस्य महेशबाबुनामधेयस्य लक्ष्मीराज्यनामदेवत्याः एरट्लगोत्रोर्भवस्य श्रीनिवासनामधेयस्य शोभाराणीनामदेवत्याः निकण्ठगोत्रोर्भवस्य शिवानन्दकुमारनामधेयस्य सुजातनामदेवत्याः पुष्पलतगोत्रोर्भवस्य शिवकुमारनामधेयस्य तुलसीनामधेयस्य उमामहेश्वरीनामदेवत्याः उडुपल्लगोत्रोर्भवस्य शिवप्रसादनामधेयस्य पद्मावतीनामदेवत्याः कमण्डलमहर्षिगोत्रोर्भवस्य श्रीनिवासनामधेयस्य नागराणीनामदेवत्याः कृष्णारगोत्रोर्भवस्य
श्रीनिवासनामधेयस्य कपिलगोत्रोर्भस्य चन्द्रलेखनामधेयस्य प्रभोनतगोत्रोर्भस्य वेङ्कटरमेशबाबुनामधेयस्य गौतमीनामदेवत्याः श्रीवत्सगोत्रोर्भस्य सुनीलकुमारनामधेयस्य सौजन्यनामदेवत्याः मार्कण्डेयगोत्रोर्भस्य गोपीनामधेयस्य लक्ष्मीनामदेवत्याः गुणवलगोत्रोर्भस्य कृष्णवीरनामधेयस्य माधुरीनामधेयस्य साईतेजनामधेयस्य केलोद्दावद्गोत्रोर्भस्य केलोत् चावान् गोत्रोर्भस्य अञ्जलीनामधेयस्य चर्णालगोत्रोर्भस्य प्रवीण साईनामधेयस्य वेङ्कटेश्वरमनामदेवत्याः भारद्वाजगोत्रोर्भस्य सुभाषचन्द्रबोसनामधेयस्य मारुति वेङ्कटनामदेयस्य विमणोलगोत्रोर्भस्य रम्यानामधेयस्य वेदबालब्रह्मर्षिगोत्रोर्भस्य नगदीश्वरनामधेयस्य चैत्रानामदेवत्याः चिरुकुलगोत्रोर्भस्य साईकिरण्नामधेयस्य दिव्यकृष्णानामदेवत्याः वेण्यगणगोत्रोर्भस्य शेषसायिप्रसन्ननामधेयस्य जपदज्ञगोत्रोर्भस्य हनुकुमारनामधेयस्य इन्दूनामदेवत्याः कोण्टिकोम्मगोत्रोर्भस्य वेङ्कटसुब्बय्यनामधेयस्य नागसुब्बय्यनामदेवत्याः अग्निशुलगोत्रोर्भस्य नागदिव्यनामधेयस्य पुलगोलगोत्रोर्भस्य गोपीचन्द्रनामधेयस्य रमादेवीनामदेवत्याः पणवत्रगोत्रोर्भस्य रघुबाबुनामधेयस्य शिवकुमारनामदेवत्याः एरवाकगोत्रोर्भस्य श्रीनिवासरेड्डिनामधेयस्य रमादेवीनामदेवत्याः वसुमनोडगोत्रोर्भस्य श्रीनिवासनामधेयस्य विनोदनामदेवत्याः शिरसुट्टगोत्रोर्भस्य गीतारामनामधेयस्य कळवेलगोत्रोर्भस्य लतानन्दिनीनामदेवत्याः वसिष्ठगोत्रोर्भस्य अनितनामधेयस्य नागदेवीव्यनामदेवत्याः शेट्लगोत्रोर्भवस्य नरसिंहनामधेयस्य जनगुलगोत्रोर्भवस्य शुभारेड्डिनामधेयस्य आदिलक्ष्मीनामदेवत्याः कौण्यगोत्रोर्भस्य करुणाकरनामधेयस्य श्रीदेवीनामदेवत्याः कौण्यगोत्रोर्भस्य चन्नमल्लुनामधेयस्य साम्बलक्ष्मीनामदेवत्याः कमण्डलगोत्रोर्भस्य नरसिंहनामधेयस्य नन्दिनीनामदेवत्याः सुधारगोत्रोर्भवस्य यज्ञनारायणनामधेयस्य अरुणनामदेवत्याः रावियागोत्रोर्भवस्य नेहरूनामधेयस्य सीतारामनामदेवत्याः कट्टगोत्रोर्भवस्य शोभनाद्रनामधेयस्य सुलोचनामदेवत्याः शिवच्चगोत्रोर्भवस्य शिवशङ्करशर्मनामधेयस्य दीप्तिनामदेवत्याः पशुमनेलगोत्रोर्भवस्य वासुनामधेयस्य साम्राज्यलक्ष्मीनामदेवत्याः कोणालगोत्रोर्भवस्य नागश्रवन्तिनामधेयस्य कमण्डलगोत्रोर्भवस्य अनदीपनामधेयस्य नागेन्द्रगोत्रोर्भवस्य श्रीरमा पवनकुमारनामधेयस्य विजयदुर्गनामदेवत्याः कौण्यगोत्रोर्भवस्य वीरवेङ्कटराममोहनरावनामधेयस्य राज्यलक्ष्मीनामदेवत्याः नोलगोत्रोर्भवस्य हंसिनीनामदेवत्याः मुलगुलगोत्रोर्भवस्य शिववेङ्कटनागराजनामधेयस्य पालबेल्लगोत्रोर्भवस्य अनूषनामदेवत्याः पशुपलेडगोत्रोर्भवस्य नागलक्ष्मीनामधेयस्य काशिपालगोत्रोर्भवस्य साईकृष्ण श्रीललितनामदेवत्याः यजमानस्य सहकुटुम्बस्य सबान्धवस्य सरक्षकस्य आयुष्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विधबलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थफलसिद्ध्यर्थं भक्तिज्ञानयोग्यताफलसिद्ध्यर्थं समस्तवंशाभिवृद्ध्यर्थं गोत्राभिवृद्ध्यर्थं शरीर आरोग्यताफलसिद्ध्यर्थं धनकनकवस्त्वाहनपुत्रपौत्राभिवृद्ध्यर्थं श्रीवल्लीदेवसेना समेत श्री सुब्रह्मण्य स्वामदेवताः प्रीतये यजमानस्य हस्तेन सर्परूपी सुब्रह्मण्य स्वामदेवताः प्रतिष्ठा प्रतिमारूपेण संकल्पित ध्यानावाहनादि षोडशोपचारसहित पूजां करिष्यामः। అశ్వశ్రీగురుభ్యో నమో నమః. భగవద్బంధువులారా, శ్రీవైదిక ధర్మపీఠం యొక్క ఆధ్వర్యంలో అనేక మంది భక్తులు అనేక కామ్యార్థమై ఎన్నో నాగ ప్రతిష్టాపన కార్యక్రమాలు నిర్వహించి ఉన్నారు. భక్తుల యొక్క కోరిక మేర ప్రతిష్టాపన విగ్రహాలకి ప్రతి మంగళవారం కూడా యథావిధిగా విగ్రహాలన్నీ చక్కగా కడిగి వాటికి మంచి అలంకరణ చేసి ఏదైతే ప్రతిష్ఠించిన భక్తులందరికీ కూడా ఎంతో మంచి చేకూరాలన్న యొక్క సదుద్దేశ్యంతో సంకల్పించిన యొక్క భక్తులు అంటే మంగళవారం పూజలకు ఎవరైతే రుసుము చెల్లించారో వారి యొక్క భక్తుల యొక్క గోత్రనామాలతో ప్రతిష్ఠించిన విగ్రహాలకు పూజాది కార్యక్రమాలు జరుగుతున్నాయి. దానిలో భాగంగా ఈరోజు మనకి జూలై 21వ తేదీ మంగళవారం చక్కగా సప్తమి, ఈరోజు విశేషమైన రోజు. ప్రతిష్టాపన విగ్రహాలన్నిటికీ కూడా ఈ యొక్క వీడియో కంటిన్యూషన్లో విగ్రహాలకు చేసే యొక్క పూజాది క్రతువుల కార్యక్రమాలు కూడా కంటిన్యూషన్లో ఉంటాయి. ఎవరైనా సరే గోత్రనామాలు సవ్యంగా అంటే తప్పుగా వచ్చినట్లయితే మాత్రం మాకు వాట్సాప్లో మెసేజ్ చేయండి, సరిదిద్ది మంచిగా చెప్పడానికి ప్రయత్నిస్తాము. తర్వాత ఎవరైనా ఆసక్తి ఉన్న భక్తులు కూడా మీ గోత్రనామాలు చక్కగా నమోదు చేసుకోవచ్చు. సంవత్సర కాలము 6 నెలలు 3 నెలలు ఇలా భక్తుల యొక్క కోరిక మేర ప్రతిష్ఠించిన విగ్రహాలకి పూజాది క్రతువుల కార్యక్రమాలు జరుగుతూ ఉన్నాయి. అందరికీ కూడా సర్పానుగ్రహం ద్వారా మీకు మీ కుటుంబానికి ఎంతో మంచి చేకూరాలని కోరుకుంటూ సర్వే జనా సుఖినో భవంతు.